शैलनाथम श्रीदेवराजम घटगाद्रिसिंह कृष्णेन साकं यतिराजमीडे स्वप्ने च दृष्टान् मम देशिकेन्द्रान् यतीश्वरं प्रणम्याहं वेदान्तार्यं महागुरुं करोमि बालबोधार्थं यतीन्द्रमतदीपिकाम् सर्वं पदार्थजातम् श्रीमन्नारायणैवचिदृष्टाद्वैतं तत्त्वं भक्तिप्रपत्तिभ्यां प्रसन्नस्य एव उपायः अप्राकृतदेशविशिष्टस्य एव प्राप्य निवेदान्तवाक्ये प्रतिपादयतां व्यासमोहाय मदेन भारूचिब्रह्मदन्दिल्यमिडाचार्य श्रीवराङ्कुशनाथयामुनिमुनियतीश्वरप्रभृतीनां बालबोधनार्थं यतीन्द्रमतदीपिकाख्या शारीरिकपरिभाषा महाचार्यकृपावलम्बिना मया यथामति सङ्ग्रहेण प्रकाश्यते। प्रतिज्ञां विधाय अग्रे प्रतिपाद्यमानानां पदार्थानां उद्देशः क्रियते। ग्रन्थस्य प्रवृत्तिः एव उद्देशः, लक्षणं, परीक्षा इति त्रिधा भवति। नाम्ना प्रतिपाद्यमानपदार्थ संकीर्तनम् उद्देशः, नाम्ना वस्तुसंकीर्तनम् उद्देशः, प्रतिपाद्यमानस्य वस्तुनः अत्र नाम्ना संकीर्तनम्, अनन्तरं संकीर्तितस्य वस्तुनः असाधारणधर्मकथनं लक्षणम्। प्रतिपाद्यमानः विषयः कः इति स्थूलरूपेण तु प्रोक्तं यतीन्द्रमतदीपिका शारीरकपरिभाषा इति। शारीरकपरिभाषाः काः अत्र निगद्यन्ते इति नाम्ना आदौ सङ्कीर्तनं क्रियते। प्रतिपाद्यमानानां पदार्थानां केवलं सङ्कीर्तनं, नाम्ना सङ्कीर्तनं विभागपुरस्सरं, ततश्च प्रत्येकस्य पदार्थस्य असाधारणधर्मकथनमेव लक्षणम्, अनन्तरञ्च विचारः विमर्शः। सङ्कीर्तितस्य पदार्थस्य यत् असाधारणधर्मरूपेण उपपादितं तत् सम्भवति न वा, सम्भवति अथवा न सम्भवति, अथवा इतोपि परिष्कारादिकम् अपेक्षितं, कृतेन तेन परिष्कारेण तल्लक्षणं लक्ष्ये सम्भवति, योजितं भवति, युक्तं भवति इत्याकारकः यः विमर्शः भवति, अथवा अन्यशास्त्रेषु प्रतिपादितेन अर्थतत्त्वेन सह अस्य समन्वयः आहोति चेत्, विरोधः अस्ति चेत् तादृशविरोधविषये विचारः इत्यादिकं सर्वमपि विमर्शस्थाने आयाति, नाम परीक्षास्थाने समायाति इत्यर्थः। एवं रूपेण ग्रन्थस्य प्रवृत्तिक्रमः, अतः अत्रापि तादृशं प्रवृत्तिक्रममेव अनुसृत्य अत्रापि आदौ इदानीं पदार्थानां नाम्ना वस्तुसङ्कीर्तनं करोति। अत एव एषः ग्रन्थभागः उद्देशग्रन्थः इत्युच्यते। किं सर्वं पदार्थजातं प्रमाणप्रमेयभेदेन द्विधा भिन्नं प्रमाणानि त्रीण्येव प्रमेयं द्विविधं द्रव्याद्रव्यभेदात् द्रव्यं च द्विविधं जडमजडञ्चेति
जडं च द्विविधं प्रकृतिः कालश्चेति प्रकृतिः चतुर्विंशति तत्त्वात्मिका कालस्तु उपाधिभेदेन द्विविधः अजडं च द्विविधं पराग प्रत्यगच्छेति परागपि द्विधा नित्यभूतिः धर्मभूतज्ञानं चेति प्रत्यगपि द्विविधः जीवेश्वरभेदात् जीवस्त्रिविधः बद्धमुक्तनित्यभेदात् बद्धो विद्विधः मुमुक्षुर्मुमुक्षुर्भेदात् बुभुक्षुर्द्विविधः अर्थकामपरो धर्मपरश्चेति धर्मपरो द्विविधः देवतान्तरवरो भगवत्परश्चेति भगवन्मुमुक्षुर्द्विविधः कैवल्यपरो मोक्षपरश्चेति मोक्षपरो द्विविधः भक्तप्रपन्नश्चेति प्रपन्नश्च द्विविधः एकान्ती परमेकान्ती चेति परमेकान्ती द्विविधः दृप्तार्थभेदात् ईश्वरः पञ्चधा परव्युहविभवान्तर्यां चावतारभेदात् पर एकधा व्यूहश्चतुर्धा वासुदेवसङ्कर्षण प्रद्युम्नानिरुद्धभेदात् केशवादिव्यूहान्तरमत्रैवान्तर्भवति मत्स्यादयो विभवाः पुनरनन्ताः अन्तर्यामी प्रतिशरीरमवस्थितः अर्चावतारस्तु श्रीरङ्गवेङ्कटाद्रिहस्तिगिर्यादवादघटिकाचलादिषु सकलमनुजनयनविषयताङ्गतो मूर्तिविशेषः अद्रव्यन्तु सत्त्वरजस्तमः शब्दस्पर्शरूपरसगन्धसंयोगशक्तिभेदात् दशथैव एवम् उद्देशग्रन्थः लोके नैकाः पदार्थाः अस्मद्दृष्टिगोचराः भवन्ति तेषां सर्वेषां परिज्ञानम् अपेक्षितम् यतोहि इतः पूर्वं श्रीमन्नारायण एव तत्त्वं तच्च तत्त्वं चिदचिद्विशिष्टम् इत्युक्तम् सः एव प्राप्यः स एव उपास्यः न केवलं तावदेव स एव भक्तिप्रपत्तिभ्यां प्रसन्नः उपायः इत्युक्तम् तर्हि प्राप्यस्य तस्य परमपुरुषस्य परिज्ञानं विना प्राप्ता एषः जीवः उपासकः तम् अधिगन्तुं नार्हति प्राप्तुं नार्हति अतः परमपुरुषस्य परिज्ञानम् अपेक्षितम् परमपुरुषस्तु निराकारः निर्विशेषः एकः सः इत्येवं रूपेण तु नास्ति तदेकं परन्तु विशिष्टम् एकं चिदचिद्भ्याम् इत्युक्तं तर्हि चिदचिदोः विशिष्टरूपेणैव परमपुरुषस्य परिज्ञानं पूर्णं भवति अन्यथा अपूर्णं अपूर्णेन ज्ञानेन पूर्णस्य तस्य प्राप्तिः न भवति अतः पूर्णपरिज्ञानमिति चेत् विशेषणविशिष्टस्य तस्य परिज्ञानं तर्हि विशेषणं किमिति अवगन्तव्यं चित्तत्वम् अवगन्तव्यम् अचित्तत्वम् अवगन्तव्यम् चित्तत्वमिति चेत् अयं जीवः तर्हि जीवस्वरूपम् अनिवार्यं प्रकृतितत्त्वस्यापि स्वरूपम् अवगन्तव्यम् इदम् इत्थम् एवम् इत्येवं रूपेण दृढपरिज्ञानं प्रकृतितत्त्वस्यापि तत्रापि विशिष्टरूपेण अस्य प्रपञ्चस्य परिज्ञानम् अनिवार्यम् इत्यर्थः नाम जडप्रपञ्चस्य चित्प्रपञ्चस्य इति उभयोः परिज्ञानं विना
ईश्वरस्य परिज्ञानं परमपुरुषस्य परिज्ञानं पूर्णं न भवति। अतः चिदचिदात्मकस्य अस्य प्रपञ्चस्य परिज्ञानं परमपुरुष परिज्ञान आधारभूतम् इत्यर्थः। विशेषणज्ञानं भवति चेदेव खलु विषये विशेषस्य तस्य विशेष्यस्य तस्य परिज्ञानेन सह परमपुरुषस्य परिज्ञानं पूर्णं भवति, अन्यथा तु न। अतः प्रपञ्चपरिज्ञानमपेक्षितं, तर्हि प्रपञ्चः कीदृशः? स च प्रपञ्चः, प्रपञ्चे अनेकाः सहस्राधिकाः पदार्थाः वर्तन्ते, नामशः एकैकस्यापि परिज्ञानं नहि पूर्णाय भवति। जन्मसहस्रं भवति चेदपि न पूर्णं भवति। अतः विभज्यपरिज्ञानमपेक्षितम्। तो चित्वेन रूपेण जीवस्य परिज्ञानम्, अचित्वेन रूपेण जडत्वेन रूपेण प्रकृतेः परिज्ञानम्। तर्हि एतेषां पदार्थानां सर्वेषाञ्च परिज्ञानमपेक्षितं, तदपि परिज्ञानं कीदृशं? यथार्थं ज्ञानमपेक्षितम्। यथार्थज्ञानमपि कथमपेक्षितं? प्रमाणपुरस्सरमपेक्षितम्। अन्यथा ज्ञानं प्रमाणपुरस्सरं नाधिगतं, तर्हि तत् दृढं न भवति। इदमित्थम् इत्येवं रूपेण स्वरूपपरिज्ञानं न भवति। अतः प्रमाणपुरस्सरमवगन्तव्यं। तर्हि जगतीतले विद्यमानानि निखिलान्यपि वस्तुजातानि प्रमेयान्येव। प्रमा नाम यथार्थज्ञानं, यथार्थज्ञानेन प्रमया ज्ञेयः अवगम्यः प्रमेयः, अवगन्तुं योग्यः इत्यर्थः। नाम सर्वोऽपि पदार्थः यथार्थज्ञानविषयो भवितुमर्हति। ज्ञानस्य विषयः न भवति इति एकमपि तत्त्वं नास्ति जगति। सर्वं प्रमेयं। यथार्थज्ञानेन अवगन्तुं यत् साधनं भवति तत् प्रमाणम्। एकदृष्ट्या प्रमाणमपि प्रमेयमेव। प्रत्यक्षम् अनुमानम् उपमानं प्रमाणम् इति चेत् प्रमाणस्य परिज्ञानमपि अपेक्षितं खलु। तदानीं प्रमाणमपि एकं प्रमेयं। प्रमासाधनं प्रमाणं, यथार्थज्ञानसाधनं प्रमाणं, प्रमायाः विषयः प्रमेयः, यथार्थज्ञानविषयः प्रमेयः। अतः जगतीतले विद्यमानानां पदार्थानां स्थूलरूपेण एकः विभागः इति चेत् प्रमाणप्रमेयरूपेण। एकरीत्या तु सर्वेपि प्रमेयाः एव। तेषां परिज्ञानार्थं कश्चन विभागः प्रमाणप्रमेयरूपेण। तत्र प्रमाणं कतिविधं? त्रिविधं। प्रमायाः साधनं, यथार्थज्ञानस्य साधनं प्रत्यक्षम् अनुमानं शब्दः इति। उपमानम् इत्येवं रूपेण पृथक् प्रमाणं नैयायिकाः अङ्गीकुर्वन्ति, परन्तु एतेषां दृष्ट्या तत्र उपमानस्य पृथक् प्रमाणरूपेण अङ्गीकारः नास्ति। उपमानम् अनुमाने एव अन्तर्भवति इत्येवं रूपेण सङ्कीर्तयन्ति। अतः प्रत्यक्षम् अनुमानं शब्दः इति त्रीण्येव प्रमाणानि, त्रीण्येव इत्युक्तम्। अधिकस्यापि आवश्यकता नास्ति, न्यूनमपि नास्त्यर्थः। नाम जैनबौद्धादयः ये परं शब्दमपि न अङ्गीकुर्वन्ति, तेषां दृष्ट्या तु प्रत्यक्षम् एवञ्च अनुमानम् इति प्रमाणद्वयमेव। चार्वाकानां दृष्ट्या तु प्रत्यक्षमेकमेव प्रमाणम्। अतः एवञ्च मीमांसकाः, वेदान्तिनः, अद्वैतवेदान्तिनः इत्येतेषाञ्च दृष्ट्या प्रमाणपञ्चकं, प्रमाणषट्कम् इत्यादिकञ्च यत् विभिन्नं मतादिकं वर्तते तत्सर्वं निरस्य त्रीण्येव इत्येवं रूपेण एव कारेण तेषां सर्वेषां मतानां निरसनं प्रदर्श्य केवलं प्रमाणानि त्रीणि। अन्येषाम् अन्यमतस्कैः, मतस्थैः, मतान्तरस्थैः उक्तानां प्रमाणानाम् अत्रैव त्रिष्वेव अन्तर्भावः इति।
अभिप्रायः अनुपलब्धिः एवञ्च अभावः इत्यादीनां सर्वेषाञ्च अत्रैव अनुमानन्तर्भावः अनुपलब्धिः तु साक्षात् अनुमाने एव अन्तर्भवति अभावः अनुपलब्धिः अर्थापत्तिः अनुमाने अन्तर्भवति अनुपलब्धिः अभावरूपः अतः तस्य प्रमाणरूपेण स्वीकारस्य आवश्यकता एव नास्ति एवं रूपेण एतेषां सर्वेषाञ्च प्रमाणानाम् उक्तेष्वेव अन्तर्भावात् त्रीण्येव प्रमाणानि एतादृशैः त्रिभिः प्रमाणैः जगतीतले विद्यमानं निखिलं प्रमेयतत्त्वं विषयरूपेण उपादाय अधिगन्तुं पारयति ज्ञातुं पारयति इत्यर्थः तर्हि प्रमेयं कतिविधम् इति जिज्ञायाय सायां सत्याम् अग्रे उक्ति प्रमेयञ्च द्विविधं द्रव्यात् द्रव्यभेदात् प्रमेयं द्रव्यम् अद्रव्यम् इत्येवं रूपेण द्विविधम् जगतीतले द्रव्यभिन्नम् अद्रव्यं द्रव्यभिन्नं कः गुणः दशधैव अद्रव्याणि इति अग्रे अन्ते उपपादयति ते सर्वेपि गुणाः खलु सत्त्वरजस्तमाः तमांसि रूपरसगन्धस्पर्शस्पर्शाः स्पर्शादयः स्पर्शशब्दाः अथवा शब्दस्पर्शरूपरसगन्धाः यथा कृतमपि वक्तुं शक्यते संयोगः शक्तिः एते सर्वेपि गुणाः अतः द्रव्यम् आश्रित्य भवन्ति ये ते गुणशब्देन कीर्तिताः नैयायिकैः येभिः अद्रव्यशब्देन कीर्तिताः इत्यर्थः केषाञ्चन गुणानां एते द्रव्ये अन्तर्भावं कुर्वन्ति केषाञ्चन द्रव्याणाम् एते गुणे अन्तर्भावं कुर्वन्ति इत्येवं रूपेण कश्चन विभागः शक्तिं तु पृथक् रूपेण नाङ्गीकुर्वन्त्येव नैयायिकाः एते शक्तिमपि एकं पदार्थरूपेण अङ्गीकुर्वन्ति अद्रव्यरूपेण अङ्गीकुर्वन्ति संयोगः तु अस्त्येव अन्येषाञ्च उक्तेष्वेव अन्तर्भावात् पृथग्रूपेण चतुर्विंशतिः इत्यादिरूपेण यत् कीर्तनं वर्तते तादृशरूपेण अङ्गीकारस्य आवश्यकता नास्ति इति एतेषाम् अभिप्रायः इत्यर्थः एवञ्च द्रव्यम् अद्रव्यं तर्हि द्रव्यं नाम किं द्रव्यस्य लक्षणं किं कथं द्रव्यभिन्नम् अद्रव्यम् एतादृशं भवति इत्यादिकं तु अग्रे लक्षण उपपादनवेलायां पश्यामः केवलमिदानीं विभाग अनुगुणं पदार्थानाम् उद्देशक्रममेव आलोक्य अग्रे सरामः एतेषां दृष्ट्या तु एकदृष्ट्या विकारास्पदं द्रव्यं यस्य विकारः भवति तद्द्रव्यम् एवं विकारास्पदत्वं तत्रापि अस्ति तत् कथम् इत्यादिकं तु अग्रे पश्यामः सो द्रव्यम् अद्रव्यम् इत्येवं रूपेण विभागः तच्च द्रव्यं पुनः द्विविधं जडद्रव्यं जडद्रव्यम् अजडद्रव्यं चेति जडाः पाषाणादयः अजडाः वयं सर्वेपि सस्यादयः अपि नाम यत्र प्राणानाम् उपस्थितिः भवति तानि इत्यर्थः एवञ्च जडद्रव्यम् अजडद्रव्यं जडञ्च द्विविधं प्रकृतिः कालः जडपदार्थाः प्रकृतिपदार्थः प्रकृतिः जडपदार्थः यश्च वेदान्तिनां दृष्ट्या सत्त्वरजस्तमोभूयिष्ठं तत् जडद्रव्यं प्रकृतिः इत्यर्थः प्रकृतिः सत्त्वरजस्तमात्मतमोरूपा एव खलु जगतीतले विद्यमानानि निखिलानि इमानि जडद्रव्याणि प्रकृतितत्त्वानि इत्यर्थः एवञ्च कालः अपि जडतत्वं
भूतकालः वर्तमानकालः भविष्यत्कालः इत्येवं रूपेण विद्यमानः एषः कालः अपि जडपदार्थः चेतनपदार्थो नास्ति या च यश्च जडपदार्थः प्रकृतिः वर्तते या च जडपदार्थः प्रकृतिः इत्येवं रूपेण कीर्त्यमाना वर्तते सा प्रकृतिः चतुर्विंशतितत्त्वात्मिका तत्रैव पृथिवी आपः तेजः जलं वायुः एवञ्च गन्धस्पर्शरूपसादयः एते सर्वेपि तत्रैव नाम चतुर्विंशतितत्त्वात्मिका एषा प्रकृतिः एतस्यां प्रकृतौ चतुर्विंशतितत्त्वानि भवन्ति पञ्चभूतानि पञ्चतन्मात्राणि पञ्चज्ञानेन्द्रियाणि पञ्चकर्मेन्द्रियाणि एवञ्च अन्तःकरणं मनः एवं रूपेण चतुर्विंशतितत्त्वात्मिका एषा प्रकृतिः सत्त्वं रजः तमः अपि अत्रैव तत्रापि भवति चतुर्विंशतित्वानां मध्ये न तत्र न भवति प्रकृतिः एव एतादृश गुणत्रयीमयि गुणत्रयमयी इत्यर्थः एतादृशी प्रकृतिः चतुर्विंशतित्वात् तदपि कथम् एतेषामपि प्रकृतौ कथं विभागः इत्यादिकं तु अग्रे उपपादयति कालः त्रिविधः वर्तमानकालः भूतकालः भविष्यत्कालः इत्येवं रूपेण त्रिविधः कालः वस्तुतः एक एव कालः उपाधिवशात् त्रैविध्यं तस्यैव पुनः निमेषः काष्ठा इत्यादिरूपेणापि होरा पक्षः मासः ऋतुः इत्यादिरूपेणापि यो विभागो वर्तते सोऽपि विभागः पुनः औपाधिकः एव विभागः इत्यर्थः प्रकृतिः चतुर्विंशतिकालस्तु उपाधिभेदेन त्रिविधः एवञ्च जडम् अजडम् अजडद्रव्यं यत्र प्राणाः भवन्ति चैतन्यं भवति तादृश अजडद्रव्यं द्विविधं पराक्तत्वं प्रत्यक्तत्वम् इत्येवं रूपेण पराक् एवञ्च प्रत्यक् अन्योर्मध्ये ईषद्भेदः पराक्तत्वम् इति चेत् स्वस्मै स्वतो भासमानं प्रत्यक्तत्वम् इति चेत् परस्मै स्वतो भासमानम् अन्ततो गत्वा अजडम् इति चेत् स्वतो भासमानं स्वप्रकाशं वस्तु इत्यर्थः नित्यविभूतिः धर्मभूतज्ञानं जीवः ईश्वरः एते चत्वारः अपि अजडतत्त्वरूपेण उक्ताः नाम स्वप्रकाशरूपेण विद्यमानाः इत्यर्थः यथा दीपस्य कृते अपरस्य प्रकाशस्य आवश्यकता नास्ति दीपः स्वामपि प्रकाशयति अन्यानपि प्रकाशयति एवं जीवः स्वतो भासमानः स्वप्रकाशः ईश्वरः अपि स्वप्रकाशः एवं यत् ज्ञानं वर्तते तदपि स्वप्रकाशम् अस्ति येन ज्ञानेन अहं प्रकृतिमण्डले विद्यमानं निखिलं तत्त्वं ज्ञातुं प्रभवामि तादृशज्ञानमपि यत् धर्मभूतज्ञानम् इत्येवं रूपेण उच्यमानं वर्तते तत् ज्ञानमपि स्वप्रकाशं ज्ञानस्य स्वप्रकाशत्वम् एते नैयायिकाः अपि वदन्ति ज्ञान से हम चीज़ों को समझ सकते हैं ज्ञान को समझने के लिए दूसरा ज्ञान का आवश्यकता नहीं है दूसरा दीप का आवश्यकता नहीं दूसरा प्रकाश का आवश्यकता नहीं है वो स्वयं प्रकाश है एवं रूपेण यत् जीवात्मनि ज्ञानं वर्तते तद् ज्ञानं स्वप्रकाशः जीवः अपि स्वप्रकाशः
जीवात्मनि विद्यमानं ज्ञानं धर्मभूतं ज्ञानं, जीवात्मा स्वतः ज्ञानस्वरूपः, अतः सः धर्मी ज्ञानं, जीवात्मनि विद्यमानं ज्ञानं धर्मज्ञानं एवं रूपेण धर्म धर्मी रूपेण विभागः ज्ञायते। अतः जीवः एवञ्च ईश्वरः इति अनयोः द्वयोः अपि ज्ञानस्वरूपत्वम्। अतः जीवः ज्ञानस्वरूपः, ज्ञानस्वरूपे जीवे पुनः ज्ञानमुत्पद्यते यत् विषयरूपं ज्ञानं, घटपटादिविषयकं ज्ञानं, प्रपञ्चज्ञानं। अतः अनयोर्मध्ये भेददर्शनार्थम् अत्र एतस्य ज्ञानस्य कृते धर्मभूतं ज्ञानम् इत्युक्तम्। एवञ्च नित्यविभूतिः परमपुरुषस्य त्रिपाद्विभूतिः, परमपुरुषस्य धाम, परमपुरुषस्य अक्षरं धाम यद्वर्तते तदपि स्वप्रकाशं, तस्यापि अन्यस्य प्रकाशेन तस्य प्रकाशः इति नास्ति। अतः परमपुरुषस्य धाम स्वप्रकाशम् अस्ति। त्रिपाद, त्रिपाद तीन पाद, एषः एकपाद। परमपुरुषस्य सविधे विभूतिः चतुर्धा वर्तते। विभूतिः अस्ति खलु, तद्विभूतिः यद्वर्तते तत्र भागचतुष्टयं क्रियते चेत् एकः भागः प्रकृतिमण्डलम्, अण्डकोटिब्रह्माण्डरूपेण विद्यमानम्। इतः एतदपेक्षया त्रिगुणितं भागत्रयरूपं यद्वर्तते ऐश्वर्यं, तत् तत्र अक्षरधाम्ये अस्ति। अतः सा विभूतिः एतदपि विभूतिः, एषा विभूतिः लीलाविभूतिः, एकपाद्विभूतिः, सा विभूतिः नित्यविभूतिः, त्रिपाद्विभूतिः, एतदपेक्षया त्रिगुण ऐश्वर्यविशिष्टम् इत्यर्थः। त्रिगुणितम् अधिकम् ऐश्वर्यं तत्र एवं रूपेण विद्यमानं तत् इत्यतः त्रिपाद्विभूतिः इत्युक्तं। तदेव अक्षरं धाम इति शब्दादिभिः विभिन्नैः दार्शनिकैः भिन्नभिन्नरीत्या उच्यते। वेद एव सर्वत्रापि एतेषां शब्दानां प्रयोगः अपि अस्ति। तादृशी विभूतिः अपि स्वप्रकाशः, प्रकृतिमण्डलं स्वप्रकाशं नास्ति, लीलाविभूतिः न स्वप्रकाशः, परन्तु नित्यविभूतिः स्वप्रकाशम् अस्ति। अतः नित्यविभूतिः एवञ्च धर्मभूतज्ञानम् एतदुभयम् एकः विभागः, जीवेश्वरौ अपरः विभागः। नित्यविभूतिः धर्मभूतज्ञानं पराक्तत्वं, जीवेश्वरौ प्रत्यक्तत्वं, तदेव उक्तं खलु अजडं तद्विविधं पराक् प्रत्यक् चेति पराग्विविधा नित्यविभूतिः धर्मभूतज्ञानं। जीवेश्वरौ इति प्रत्यक्तत्वं, पराक् प्रत्यगोर्मध्ये को भेदः इति चेत् चत्वारः अपि स्वप्रकाशभूताः, आदिमौ द्वौ पराग्रूपौ परस्मै स्वप्रकाशभूतौ, अन्तिमौ द्वौ जीवेश्वरौ स्वस्मै स्वप्रकाशभूतौ, स्वस्मै प्रयोजनाय। जीव का स्वप्रकाशित्व हो रहा है किसके लिए? दूसरे के लिए नहीं, मेरे लिए। ईश्वर है स्वप्रकाशः स्वस्मै, अन्यस्मै न। अतः स्वस्मै स्वप्रकाशत्वं प्रत्यक्त्वं, परस्मै स्वप्रकाशत्वं पराक्त्वं। नित्यविभूतिः स्वप्रकाशः, नित्यविभूति का स्वप्रकाश से किसी को दूसरे को कुछ प्रयोजन, अपने को तो कुछ प्रयोजन नहीं। स्वस्मै प्रकाशः नास्ति, परस्मै प्रकाशः। हम जाएंगे, वयं मुक्ताः गच्छामः, तदानीम् अस्मत् कृते तदीयं स्वप्रकाशभूतं वस्तु साक्षात् परिपूर्णरूपेण अवलोकगोचरं भवति, प्रकाशभूयिष्ठं भवति, ज्ञातं भवति, स्पष्टरूपेण भवति। तत्स्वप्रकाशः तस्मै प्रयोजनाय न प्रत्युत परस्मै प्रयोजनाय। एवं धर्मभूतज्ञानं जीवात्मनि
ये तो ज्ञानम वर्तते नाम घटपटादि विषय का ज्ञानम भवति तेन ज्ञानेन ज्ञानस्य कृते किमपि प्रयोजनं नास्ति तत्तु अस्मभ्यं प्रयोजनं नाम जीवात्मने इदं प्रयोजनं भवति जीवात्मन जीवात्मनः कृते इदं प्रयोजनम् अतः परस्मै स्वप्रकाशत्वं धर्मभूतज्ञानस्यापि अतः नित्यविभूतिः धर्मभूतज्ञानं परस्मै स्वप्रकाशं वस्तु जीवेश्वरौ स्वस्मै स्वप्रकाशं वस्तु इति पराक् तत्त्वम् एतत् प्रत्यक्तत्वम् इत्येवं रूपेण विभागः जीवेश्वरौ इत्युक्तं यः जीवः अस्ति स्वप्रकाशरूपः स्वस्मै स्वप्रकाशरूपः स्वस्मै स्वप्रकाशरूपाः इमे जीवाः अपि जीवानां मध्येपि भेदः वर्तते किमिति जीवस्त्रिविधः बद्धमुक्तनित्यभेदात् बद्धजीवः मुक्तजीवः चित्तजीवः सर्वेपि स्वप्रकाशरूपाः प्रत्यग्रूपाः स्वस्मै स्वप्रकाशरूपाः वयं सर्वेपि बद्धाः संसारे अस्मिन् परिपूर्णरूपेण संवृत्ताः सम्यक् बद्धाः बन्धिताः इत्यर्थः बद्धजीवाः वयं बद्धात् बन्धनात् ये मोक्षं प्राप्नुवन्ति परमपुरुषम् अधिगन्तुं प्रवृत्तास्सन्तः तमवाप्नुवन्ति परमपुरुषलोकं प्रविशन्ति नित्यविभूतिं प्राप्नुवन्ति परमपुरुषस्य नित्यसुखम् अवाप्नुवन्ति ते मुक्ताः इतः बन्धनात् मोक्षम् अवाप्य तं प्राप्ताः ते मुक्ताः पूर्वं बद्धाः आसन् इदानीं मुक्ताः इत्यर्थः केचन तत्रैव परमपुरुषस्य लोके एव नित्यरूपेण वर्तन्ते येषाञ्च कदापि बन्धनमेव नासीत् तादृशाः तेपि जीवाः ते च जीवाः नित्याः जीवाः बन्धः एव कदापि न भवति बन्धः भवति चेदेव खलु अनन्तरं मोक्षात् एते मोक्षं प्राप्नुवन्ति इति मुक्तत्वस्य प्रसक्तिः अतः नैते मुक्ताः प्रत्युत नित्याः सार्वकालिकरूपेण आरम्भात् अद्यावधि अग्रेपि कदापि सार्वकालिकरूपेण परमपुरुषस्य नित्यसेवायां निरताः इमे अनन्तगरुडविश्वक्सेनादयः ते नित्याः जीवाः एवं रूपेण जीवानां मध्येपि भेदः अस्ति एते सर्वेपि परमात्मानमेव प्राप्नुवन्ति परमात्मनः एव एते सर्वेपि शरीरभूताः प्रपञ्चस्य सङ्कोचकाले परमपुरुषस्य शरीरमेव प्रविशन्ति एते शरीरे एव भवन्ति नामरूपविभाग अनर्हत्वदशाम् अवाप्य सूक्ष्मरूपेण भवन्ति यदा प्रपञ्चस्य विस्तारः भवति तदानीम् इमे सर्वेपि जीवाः नामरूपभाजिनो भूत्वा परिपूर्णरूपेण विस्तारं प्राप्नुवन्ति स्वस्वकर्मानुगुणं भोगादिकमपि अनुभवन्ति एवं रूपेण विद्यमानाः इमे जीवाः बद्धमुक्तनित्यरूपेण त्रिविधाः यश्च बद्धः जीवः वर्तते स च बद्धः तत्रापि भेदोऽस्ति बुभुक्षु मुमुक्षु भेदात् बद्धः तदानीमेव मोक्षं मुक्तो भवितुमर्हति यदा मुमुक्षुता उदेति मोक्तुम् इच्छा मुमुक्षा अन्यथा बद्धः एव अन्यथा बद्धः इति चेत् कोऽर्थः भोगाभिलाषी इत्यर्थः बुभुक्षुः इत्यर्थः अतः लोके तु वयं पश्यामः भोक्तुम् इच्छवः एव बहवः जीवाः वर्तन्ते नागराः नगरादिषु
उपवासं कामयन्तः तत्रैव निरताः प्रकृतिमण्डले विद्यमानभोगादिषु आसक्ताः भवन्ति ते बुभुक्षवः जीवाः केचन जीवाः एतादृशाः मोक्षम् अभिलषन्तः तन्मार्गे प्रवृत्ताः भवन्ति परमपुरुषस्य ध्यानार्चनप्रणामादिषु निरताः भवन्ति उपासनादिषु निरताः भवन्ति अध्यात्मग्रन्थादीनाञ्च तत्सम्बन्धिपरमपुरुषविषयप्रतिपादकानाञ्च ग्रन्थादीनाञ्च अध्ययने अध्यापने कथावार्तादिषु निरताः भवन्ति एते मुमुक्षवः जीवाः मोक्तुमिच्छवः अतः बुभुक्षु मुमुक्षुभेदेन जीवः पुनः बद्धः जीवः विविधः पश्यतु प्रत्यक्तत्वं स्वस्मै स्वपो स्वतो भासमानरूपं जीवतत्वं बुभुक्षुमुमुक्षुरूपेण वर्तते बुभुक्षुरूपेणापि विद्यमानः एषः एते मुमुक्षुरूपेणापि एषः विद्यमानः भवति इत्यर्थः बुभुक्षवः के इति तु वयं तु जानीमः एव मुमुक्षूणां मध्ये अपि भेदः अस्ति मोक्तुमिच्छवः मोक्तुमिच्छन्ति परन्तु तेषां मध्ये अपि भेदोऽस्ति मुमुक्षुर्विविधः अच्छा बुभुक्षु मध्ये अपि भेदः अस्ति अर्थकामपरः धर्मपरः भोक्तुमिच्छन्ति भोगम् अभिलषन्ति धर्ममार्गे भोगमभिलषन्ति केचन केचन तु अर्थपराः धर्मपराः भूत्वा कामपराः भूत्वा धर्मं सर्वथा पूर्णरूपेण परित्यज्य भोगाभिलाषिणः भवन्ति अर्थपराः भवन्ति अर्थः किमर्थमिति चेत् कामोपभोगार्थं यावदधिकं तावत् परिपूर्णरूपेण अर्जने निरतास्सन्तः कामोपभोगार्थमेव उपयुञ्जन्तः तत्रैव रताः भवन्ति परिपूर्णरूपेण परमपुरुषस्य परमानुग्रहेण प्राप्तम् इदं पाञ्चभौतिकं शरीरमपि सर्वथा विशीर्णं यथा भवेत् तथा भोगादिषु निरताः भवन्ति अर्थकामपराः भवन्ति कामोपभोगपरकाः इमे तत्साधनत्वेन अर्थाभिलाषिणः भवन्ति अन्ये तु धर्मपराः बुभुक्षवः धर्ममार्गेण भोगम् आश्रमधर्मवर्णधर्मादिकञ्च परिपूर्णरूपेण परिरक्षन्तः भोगस्य कालनियमादिकं विषयनियमादिकञ्च शास्त्रोक्तक्रमेण उपादाय भोगं कुर्वन्तः अग्रे सरन्ति एते धर्मपराः बुभुक्षवः धर्ममार्गे एव भवति यज्ञयागाद्यनुष्ठानादिकमपि कुर्वन्ति कुर्वन्तः भोगमनुभवन्ति परन्तु स च भोगः धर्मपरो भोगः अधर्मभोगः नास्ति कामभोगपरकः भोगः नास्ति अतः एवं रूपेण विद्यमानाः अपि बुभुक्षवः लोके भवन्ति अतः तत्तादृश बुभुक्षुजीवमध्ये एवं रूपेण दैविध्यम् अर्थकामपरः धर्मपरश्चेति धर्मपरो द्विविधः देवतान्तरपरो भगवत्परश्चेति धर्ममार्गेण भोगमनुभुङ्क्ते बुभुक्षुः एव स्वर्गादिकञ्च यत्किमपि शास्त्रेषु उपपादितं तादृशं भोगम् अनुभोक्तु कामः तादृशं यज्ञयागाद्यनुष्ठानादिकं तत्तद्देवता आराधनादिकं यासां च देवतानां
आराधनेन तादृशं स्वर्गादिकम् अवाप्तुं शक्नोति। स्वराज्यं प्राप्तव्यमिति स्वराज्यकामः धर्ममार्गेण। पूर्वं राजानः भोगिनः आसन् परन्तु धर्ममार्गे भोगं कुर्वन्तः आसन्, भोगाभिलाषिणः, परन्तु धर्ममार्गे भोगः इति चेत् तत्तद्देवताकयागादिकं निखिलञ्च अनुष्ठाय तन्मार्गेण तत्तद्भोगं, स्वाराज्यकामनास्ति चेत् तदर्थं तादृशं यज्ञादिकमनुष्ठाय तद्वारा तादृशं स्वाराज्यम् अवाप्य तादृशस्वाराज्येन च अनुभवादिकञ्च अवाप्य भोगं प्राप्नुवन्तः आसन्। ऐश्वर्यकामनास्ति चेत् एवं कारीर्य वृष्टिकामः, वृष्टिः अपेक्षिता चेत् लोकस्य कृते तदानीं तादृशमपि कर्म धर्ममार्गानुगुणम् अनुसृत्य तादृशवृष्टिरूपं फलम् अवाप्य तद्वारा परिपूर्णरूपेण प्रजानां संरक्षणपुरस्सरं स्वयं भोगादिकम् अनुभवति स्म। एतादृशः भोगः धर्मपरः भोगः, देवतान्तरपरः भोगः। केचन तु भगवत्पराः बुभुक्षवः भोगं कामयन्ते, परन्तु स च भोगः भगवत्परः एव भोगः भवेत्। यथा भगवत्प्रसादभूतञ्च निखिलञ्च अनुभवामः वयम्, अन्नपानादिकमपि विशिष्टवेषेण स्वीकुर्मः परन्तु भगवन् निवेदितप्रसादरूपेण। मन्दिरादिकं भवनादिकम् अन्यद् यत्किमपि भोगादिकम् अपेक्षितं तत्सर्वं भगवत्प्रसादरूपेण विद्यमानं तदन्तर्भूतत्वेन रूपेण यदायाति तादृशं सर्वमपि उपादाय वयम् अनुभवामः। एतादृशः एकः यो भोगः वर्तते स च भोगः भगवत्परः भोगः। तादृशं भगवत्परं भोगं कुर्वन्तः भुञ्जन्तः विद्यन्ते इमे बुभुक्षवः जीवाः, भोक्तुमिच्छवः जीवाः, धर्मपराः जीवाः इत्यर्थः। अतः धर्मपरजीवानां मध्ये इमे भगवत्पराः जीवाः इत्यर्थः। देवतान्तरपरो भगवत्परश्चेति बुभुक्षुः खलु ततश्च भगवत्परो भूत्वा भोगं कुर्वन्तः। इदानीं समेषां सर्वेषाम् एकदृष्ट्या भगवत्परभोगः एव, भगवन्तमाश्रित्य तदाधारेण तदीयमन्दिरादिना तदीयपाकालयादिना तच्छेषभूतेन यानादिना भोगं वयं प्राप्नुवन्तः स्मः। अतः भगवत्पराः बुभुक्षवः एव एकदृष्ट्या भोग वयं मुमुक्षुस्तरं परिपूर्णरूपेण न अवाप्तवन्तः। धर्मपराः देवतान्तरपराः अपि न, भगवत्पराः। एवं रूपेण इमे मुमुक्षवः बुभुक्षवः जीवाः अपि लोके भवन्ति। धर्मकार्यादिकं यज्ञयागादिकमनुष्ठाय तेन प्राप्तेन धनेन भोगादिकं प्राप्नुमः। भगवत्पर धर्मकार्यादिकं विधाय तद्वारा वयमपि भोगं प्राप्नुमः इति, वयमपि एकरीत्या बुभुक्षवः जीवाः इति वक्तुं शक्नुमः। धर्मपराः अधर्ममार्गे तु न। एवञ्च बुभुक्षु मुमुक्षुभेदेन इति पूर्वमुक्तं, तर्हि मुमुक्षुः जीवः मोक्तुमिच्छुः जीवः यो वर्तते तेषां मध्ये कथं भेदः भवति? कश्चन मोक्षमिच्छति परन्तु सः स्वतः एकाकी स्वां स्वयं भवितुमिच्छति, स्वात्मानुभवं स्वानुभवे एव निरतः, परानुभवे परमात्मानुभवे तस्य एवं रूपेण गतिर्नास्ति।
परमात्मानुभवे गतिरस्ति चेदपि स्वामेव परमात्मानं मत्वा अनुभवं कुर्वन् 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 भवति सः केवलपरः कैवल्यपरः केवलः स्वयं स्वामेव अवज्ञाय परिपूर्णः इत्येवं रूपेण मत्वा तत्रैव विरामं प्राप्नोति सः कैवल्यपरः अपरः तु मोक्षरूपं परमपुरुषस्य नित्यविभूतिम् अधिगन्तुं प्रवृत्तः सन् तत्परः भवति सः मोक्षपरः मुमुक्षुः जीवः एतादृशः मोक्षपरः जीवः यो वर्तते तन्मध्ये अपि भेदः अस्ति कः भक्तः प्रपन्नश्चेति एकः मुमुक्षुः परमात्मानमेव अवाप्नोति परन्तु भक्तिमार्गम् आश्रित्य गच्छति नाम भक्त्यादि भक्तिरूपं साधनम् अनुष्ठाय तम् अवाप्तुं प्रभवति इत्यर्थः तैलधारावत् अविच्छिन्नस्मृतिसन्ततिरूपं द्वात्रिंशद्ब्रह्मविद्यादिकं यद्वर्तते तत्सर्वमपि परिपूर्णरूपेण आश्रित्य तद्द्वारा भगवन्तमुपास्य भगवन्तं प्राप्नोति सः भक्तः मुमुक्षुः एते भक्तः मुमुक्षुः परमात्मपरः जीवः भगवत्परः खलु अपरः अपि भगवत्परः परन्तु सः साधनानुष्ठानं न करोति भक्तिमार्गमपि नानुतिष्ठति साक्षात् शरणागतः भवति शरणागतिस्तु अपेक्षिता एव विना शरणागतिः न भवितुमर्हति भक्तिः पूर्णा न भवति अतः साक्षात् शरणागतो भवति प्रपन्नः सः भक्तिमार्गो अस्ति चेदपि शरणागतिरपेक्षिता तर्हि साक्षात् शरणागतिरेव भवतु केषाञ्चित् कृते एषा योग्यता भवति केचन अत्यन्तम् उत्कृष्टाः भक्ताः वेदाध्ययनादिकमपि न कृतवन्तः उपासनादिकं नास्ति द्वात्रिंशत् ब्रह्मविद्यायाम् अधिकारोपि नास्ति न अध्ययनं कृतं न कृतं तथापि परमपुरुषे शरणागताः भूत्वा भगवत्पराः मुमुक्षवः भवन्ति परमात्मा तानपि अङ्गीकरोति यथा दिव्यसूरिणः केचन आसन् अन्यान्यजात्यादिषु आसन् ते सर्वेपि साक्षात् मोक्षपराः एते प्रपन्नाः मुमुक्षवः जीवाः मोक्षं प्राप्नुवन्ति अतः तत्रापि विभागः दर्शितः किमिति तादृशप्रपन्नो यो वर्तते अत्यन्तमुत्कृष्टः तत्रापि भेदो वर्तते एकान्ती प्रपन्नः परमैकान्ती प्रपन्नः इति भक्तिमार्गम् आश्रित्य तत्र आगत्य अनन्तरमपि प्रपन्नोपि भवितुमर्हति साक्षात् प्रपन्नोपि भवितुमर्हति भक्तिमार्गम् अनाश्रित्य अनधिकारत्वात् तत्र प्रवृत्तो न भवति साक्षात् शरणागतः भवति तादृशः शरणागतः प्रपन्नः यः भक्तः वर्तते स च प्रपन्नः पुनः विविधः एकान्तीप्रपन्नः परमैकान्तीप्रपन्नः एक एव अन्तः यस्य सः एकान्ति एक एव अन्तः तत्रापि पुनः परत्वम् अत्यन्तम् उत्कृष्टत्वम् तद्विना अन्यत् किमपि कथमपि नास्त्येव इत्येवं रूपेण विद्यमानः सः परमैकान्तीप्रपन्नः प्रपन्नो भूत्वा एकान्ती भूत्वा अपि परमैकान्ती भवितुमर्हति साक्षात् प्रपन्नो भूत्वा परमैकान्ती अपि भवितुमर्हति साक्षात् परमैकान्ती अपि भवितुमर्हति क्लेशो परमपुरुषस्य अनुग्रहविशेषः अनिवार्यः भक्त्याद्यनुष्ठानादिकं सर्वमपि पूर्वजन्मनि एव विहितं चेदपि अस्मिन् जन्मनि साक्षात् प्रपन्नः एव भवति शरणागतः एव
केचन अन्यान्यजातिषु विद्यमानाः अपि भक्ताः भगत् शब्देन उच्यमानाः अपि मुमुक्षवः शरणागतास्सन्तः प्रपन्नास्सन्तः परमात्मानम् अधिगच्छन्ति साक्षात्कारो भवति भगवान् तु तेडवा आवेचे लैने जायचे अतः एवं रूपेण विद्यमानाः इमे परमोत्कृष्टाः परमैकान्तिनः प्रपन्नाः एकान्ति परमैकान्ति चेति परमैकान्ति द्विविधः दृप्ताः आर्तः चेति एतत्तु अनुभवेनैव वेद्यं कश्चन अहं शरणागतः अभवम् अतः परमात्मा मां स्वीकुर्यादेव इत्येवं रूपेण किञ्चिदिव अहम्भावेन भवति किञ्चित् अहङ्कभावः सात्विकः अहम्भावः परमसात्विकः अहम्भावः सः प्रकृतिमण्डले विद्यमान बुभुक्षुजीवे विद्यमान अहम्भावः नायम् अयमहम्भावः प्रपन्नस्य अहम्भावः तो भगवान में शरणागत हो गया हो एकांति परमैकांति तक पहुंच गया परमैकांति हो गया तो मुझे तो कुछ नहीं चाहिए भगवान को नहीं ले जाए अच्छे स्वीकृत्य गच्छत्येव मां इत्येवं रूपेण मोक्षम अहम अधिगमाम्येव प्राप्नोम्येव इत्येवं रूपेण निर्णयः ईशदिव दृप्तरूपेण भवति अहंकार भूयिष्ठत्वेन रूपेण भवति अपरः तु आर्तः भवति आर्तः इति चेत् भगवतः पुरस्तात् सर्वदा दीनः भूत्वा रोदनं कुर्वाणः कब् मुझे ले जायेगा नहीं ले जायेगा तो मै सहन नहीं कर पाऊंगा इति असहमानः भवति सः आर्तः दीनः इत्यपि न वक्तव्यम् दीनत्वापेक्षयापि आर्तत्वम् इति चेत् परमपुरुषस्य विरहम् ईषदपि असहमानः वो ले जायेगा तो हि मयि रह सकता हो नहीं तो मयि रह भी नहीं पाऊंगा सः माम् उपादाय गच्छति चेदेव अहम् अत्र भवितुमर्हामि अन्यथा मम स्थितिरपि न भवितुमर्हति इत्येवं रूपेण विद्यमानः तस्य विरहं सर्वथा असहमानः यः वर्तते सः आर्तः परमैकान्ति प्रपन्नः मुमुक्षुः जीवः अतः दृप्त आर्तभेदात् तत्र भेदः किञ्चित् कालं दृप्तो भूत्वापि अनन्तरम् आर्तो भवितुमर्हति परमपुरुषस्य अनुग्रहेण दृप्तत्वमेव नायाति साक्षात् आर्तो भूत्वा परमात्मानम् अवाप्नोति अतः आर्तिः कश्चन गुणः मुमुक्षोः जीवस्य अत एव आर्तो भूत्वा एषः मुमुक्षुः परमैकान्ति जीवः कदाचित् आर्तनादमपि करोति भवन्तं विहाय अहं कथमपि भवितुं नार्हामि एतत् प्रकृतिमण्डलं मत्कृते सर्वथा न योग्यम् अत्र अहं कथम् अग्निकुण्डमध्ये यथा एकः पाञ्चभौतिकदेहविशिष्टः भवति चेत् तप्तः भवति तादृशः तापः एतस्मिन् प्रकृतिमण्डले अतः भवान् मां कथमपि इतः उन्नया इत्येवं रूपेण आर्तो भूत्वा भगवन्तं प्रार्थयमानः तत्रैव रतः यः भवति सः परमैकान्ति आर्तः मुमुक्षुः जीवः प्रत्यक्तस्वरूपः जीवः दृप्तार्थभेदात् इति जीवानाम् अपि पूर्णरूपेण विभागं प्रदर्श्य अनन्तरमिदानीं प्रत्यक्तत्वमध्ये जीवेश्वरभेदात् इति यदुक्तं
स्वस्मै स्वतो भासमानत्वेन रूपेण तत्र परमपुरुषस्य ईश्वरस्य स्वरूपं वक्ति ईश्वरस्य विभागं दर्शयति जीवेश्वरभेदादित्युक्तं जीवविभागं प्रदर्श्य इदानीम् ईश्वरः पञ्चधा ईश्वरः पञ्चधा अवस्थितः पञ्चविधः ईश्वरः इति न एक एव ईश्वरः पञ्चधा अवस्थितः पररूपेण व्यूहरूपेण विभवरूपेण अन्तर्यामिरूपेण अर्चावतारूपेण पररूपेण परमपुरुषस्य अक्षरेधाम्नि सः विराजमानः व्यूहरूपेण वासुदेवसर्गप्रद्युम्नविरुद्धरूपेण नाम परस्य विस्तारः इत्यर्थः परस्य विस्तारः चतुर्धा भवति चतुर्थस्य च चतुर्धा विभक्तस्यैव द्वादशधा भवति केशवनारायण गोविन्दमाधव इत्यादिरूपेण तादृशद्वादशानामेव पुनः विस्तारः इति चेत् तदानीं चतुर्विंशतिः इति भवति एवम् एकस्यैव एवं रूपेण परमपुरुषस्य सृष्टिक्रमे विस्तारः इत्यर्थः यतोहि सः वदति खलु अहं मां स्वयं अहं स्वयं बहु भवामि इति खलु एवं रूपेण ईश्वरस्यापि एवं रूपेण विभागः नाम व्यूहरूपेण अस्य विस्तारः ततश्च विभवरूपेण यदा च धर्मपरिरक्षणार्थं शिष्टरक्षणार्थं दुष्टशिक्षणार्थञ्च सः परमपुरुषः स्वयम् अवतारं प्राप्नोति कथं मत्स्य कूर्म वराह नृसिंह वामन बलराम वामन श्रीराम यत् कल्कि कपिल इत्यत् किमपि भिन्नभिन्नरूपेण अवतारं प्राप्नोति दशावताराः द्वादश अवताराः चतुर्विंशति अवताराः केवल तावदेव इति किं पिपीका पिपीलिकारूपेणापि अवतारं प्राप्य आगन्तुं शक्नोति किमपि दायित्वं शिष्टरक्षणमस्ति दुष्टशिक्षणं वर्तते आगत्य तत् कार्यं कृत्वा गच्छति एवं रूपेण तस्य परमपुरुषस्य विभवरूपेण दुष्टशिक्षणार्थं शिष्टरक्षणार्थं च परिरक्षणार्थं च अवताररूपेण विद्यमानं विभवस्वरूपं परमपुरुषस्य एवञ्च अन्तर्यामिरूपेण सर्वेष्वपि पदार्थेषु ते सर्वेपि पदार्थाः जानीयुः उत न जानीयुः परन्तु सः तत्र भवति लादेन् नै जानता कोऽपि वहाँ है आप जानते हैं तो भी आप में भी है एकः उपासकः सम्यक् जानाति तस्यान्तः अपि अस्ति परमदुष्टः अस्ति तस्यान्तः अपि अस्ति अणु रेणु तृण काष्ठादिषु सर्वत्रापि तस्य तस्य वस्तु जातस्य नियमनार्थं तत्तत् कर्मानुगुणं तस्य तस्य भोगादिकम् अवाप्य तम् अग्रे उन्नेतु कामः सः परमपुरुषः अन्तः अन्तर्यामिरूपेण च वर्तते स च तदपि स्वरूपं परमपुरुषस्य एकं स्वरूपं तदपि पूर्णस्वरूपमेव अङ्गुष्ठमात्रपुरुषः ज्योतिरिव अधूमकः ईशानो भूतभव्यस्य प्रत्येकस्य भूतस्य अन्तः हृदि हृदि अहमवस्थितः यन्त्रारूढानि मायया प्राणिनां देहमाश्रितः सर्वत्रापि एवं रूपेण सः परमपुरुषः अवस्थितः अन्तर्यामि एवञ्च तादृशस्य परमपुरुषस्य एकम् अर्चास्वरूपं कलिकाले परमपुरुषस्य आराधनार्थं तस्य दिव्यमङ्गलविग्रहवत्त्वबोधार्थं तस्य परमपुरुषस्य सगुणत्व साकारत्व महावैभवपूर्णत्व महोदरत्वादि परिपूर्णरूपेण परिचयार्थं तस्य परमपुरुषस्य सौशील्य वात्सल्य औदार्य चातुर्य स्थैर्य धैर्य इत्यादि गुणगणानाञ्च सर्वेषाम् अनुभवप्राप्त्यर्थं सः परमपुरुषः प्रत्येकस्मिन्नपि दिव्ये पाञ्चभौतिकरूपेण विनिर्मिते मन्दिरादिष्वपि सः परमपुरुषः
पंचोपनिषदमय स्वरूप आसते त्र मंदिरादिषु विराजते सादृशः विराजमानः सः स्वरूपः अर्चावतारस्वरूपः सोऽपि परमपुरुषस्यैव एकः स्वरूपविशेषः अतः परस्वरूपे यावत् पूर्णरूपेण परमपुरुषः अस्ति तथैव व्यूहादिषु विभवादिषु अन्तर्यामिस्वरूपेषु अर्चायां दिव्यमन्दिरादिषु च स्वरूपेषु परमपुरुषः सर्वत्रापि पूर्णरूपेण वर्तते कुत्रापि अंशतः इति नास्ति परमपुरुषस्य अंशः अर्चा परमपुरुषस्य अंशः अन्तर्यामिस्वरूपं परमपुरुषस्य अंशः रामकृष्णाद्यवतारः इत्येवं रूपेण यो भावः वर्तते सः शास्त्रीयः भावः नास्ति तस्यैव विस्तारः अयं तस्यैव स्वरूपं परमपुरुषः एव अत्रापि पूर्णरूपेण वर्तते खलु अन्तर्यामिरूपेणापि अन्यथा अत्र विद्यमानः अपूर्णः इति स्यात् किम् अपूर्णम् उपास्य अपूर्णं प्राप्तुं शक्नुमः अपूर्णम् उपास्य पूर्णत्वं प्राप्तुं न शक्नुमः खलु अतः प्राप्तिः पूर्णस्य चेत् उपास्यमानः अपि पूर्णः एव अन्तर्यामिस्वरूपेणापि पूर्णः एवञ्च विभवस्वरूपेणापि पूर्णः अर्चायां मन्दिरादिषु स्वरूपेणापि सः पूर्ण एव एवं रूपेण सः पूर्णरूपेणैव पञ्चधा अवस्थितः अघटितघटनासमर्थः सः सर्वत्र पूर्णरूपेणापि भवितुमर्हति एक एक संत को भी स्वयं अपना स्वरूप दे के रास लीला किए ना कृष्णावतार में एक एक गोपियों को भी वो स्वरूप अपना दिखा के उनको रास का सुख दिए ना एवं रूपेण सह अघट्य घटना समर्थ सह सर्वत्र पूर्ण रूपेण वर्तते एवं रूपेण यश पंचधा अवस्थित अद्रव्य तो पूर्वमेव उक्तम दशधा सत्व मृद तम शब्दस्पर्श रूप रसगंधा एवं शक्तिः संयोगः इत्येवं रूपेण अद्रव्यमपि द्रव्यभिन्नरूपेण विद्यमानं दशधा वर्तते इति एतेषां पदार्थानां वस्तूनाम् उद्देशः अत्र दर्शितः सर्वं पदार्थजातं प्रमाणप्रमेयभेदेन द्विधा भिन्नं प्रमाणानि त्रीण्येव प्रमेयं विविधम् द्रव्याद्रव्यभेदात् द्रव्यं द्विविधं जडमजडं चेति जडञ्च द्विविधं प्रकृतिः कालश्चेति प्रकृतिश्चतुर्विंशतितत्त्वात्मिका कालस्तु उपाधिभेदेन त्रिविधः अद्रव्यं तु द्विविधं पराक् प्रत्यक्षेति परागपि द्विविधः नित्यभूतिः धर्मभूतज्ञानं चेति प्रत्यक्षपि द्विविधः जीवेश्वरभेदात् जीवस्त्रिविधः बद्धमुक्तनित्यभेदात् बद्धोऽपि द्विविधः बुभुक्षो मुमुक्षुभेदात् बुभुक्षुर्द्विविधः अर्धकामपरो धर्मपरश्चेति धर्मपरो द्विविधः देवतान्तरपरो भगवत्परश्चेति भगवत्परो द्विविधः मुमुक्षुर्द्विविधः कैवल्यपरो मोक्षपरश्चेति मोक्षपरो द्विविधः तप्तः प्रपन्नश्चेति प्रपन्नश्च द्विविधः एकान्ती परमैकान्ती चेति परमैकान्ती द्विविधः दृप्तार्थभेदात् ईश्वरः पञ्चधा परव्यूहविभवान्तर्याम्यर्चावतारभेदात् पर एकधा व्यूहश्चतुर्धा वासुदेवसङ्कर्षणप्रद्युम्नानिरुद्धभेदात् केशवादिव्यूहान्तरमत्रैवान्तर्भवति मत्स्यादयो विभवाः पुनरनन्ताः अन्तर्यामि प्रतिशरीरमवस्थितः अर्चावतारस्तु श्रीरङ्गवेङ्कटादिहस्तिगिर्यादवाचलघटिकाचलादिषु सकलमनुजनेन विषयतान्ततो मूर्तिर्विशेषः
अद्रव्यं तु सत्स्वरजस्तमश्शब्दस्पर्शरूपरसगन्धस्संयोगशक्तिभेदाद्दशैव। जय श्री स्वामी।